वेल्कम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते हार्दं स्वागतं व्याहरामः। जे रामकृष्णः इति अस्मन्नामधेयं तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरणविभागे आचार्योऽस्मि। अद्य महाभाष्यस्य सप्तमे आह्निके उरण्ड्रपरः इत्यत्र अनवयवत्व पूर्वान्तत्व परादित्व पक्षविचारः इत्यंशम् आश्रित्य पाठः प्रचलिष्यति। अस्य पाठस्य मुख्याः अंशाः भवन्ति यथा प्रस्तावना, अनवयवत्वपक्षे दोषप्रदर्शनं, पूर्वान्तत्वपक्षनिरूपणं, परादित्वपक्षनिरूपणं, सिद्धान्ते पूर्वान्तत्वपक्षस्वीकारः, अन्ते पाठस्य सारः इत्येते अंशाः अस्मिन् पाठे मुख्याः भवन्ति। आदौ प्रस्तावनारूपेण किञ्चिदुच्यते। उरण्ड्रपरः इति सूत्रेण यः रेफः प्रवर्तते, किमयं रेफः अनवयवः उत पूर्वान्तः उत परादिः इति विचारः वस्तुतः अतीते पाठे एव आरब्धः। अतीते पाठे अनवयवत्वपक्षः अपि आरब्धः। तत्र अनवयवत्वे दीर्घलत्वयोः विषये दोषप्रदर्शनमपि कृतं, किन्तु दीर्घस्य विषये दोषसद्भावेपि लत्वरूपः दोषः वारयितुं शक्यते इति तत्र प्रोक्तम्। सम्प्रति अस्मिन् पाठे अनवयवत्वपक्षे इतरेषां दोषाणां प्रदर्शनम्। पूर्वस्मिन् पाठे उक्तमस्माभिः अनवयवत्वपक्षे आहत्य सप्तदोषाः भवन्ति इति। तत्र दोषद्वयस्य विचारः कृतः, इतरे ये पञ्चदोषाः अवशिष्टाः तेषां दोषाणां विषये इदानीं विचारः क्रियते। ततः अनवयवत्वपक्षस्य परित्यागोऽपि भवति इत्युच्यते। यदा अनवयवत्वपक्षः त्यक्तः पूर्वान्तत्वपक्षः स्वीकृतः, पूर्वान्तत्वपक्षे दोषत्रयमायाति, तत्र एकः दोषः वारयितुं शक्यते, किन्तु द्वौ दोषौ अवशिष्टौ। परादित्वपक्षे नवदोषाः सम्भवन्ति, द्वयोः वारणे अपि सप्तदोषाः अवशिष्टाः भवन्ति परादित्वपक्षे। अतः सिद्धान्ते किमुक्तम् इत्युक्ते न अनवयवत्वपक्षः नापि परादित्वपक्षः, किन्तु पूर्वान्तत्वपक्ष एव अभ्युपगम्यते इति। अनवयवत्वपक्षे आद्यः दोषः तन्निवारणम् इति। अत्र जागृतविलोक्यताम्। आद्यः दोषः नाम अद्यतने पाठे आद्यः दोषः। यतोहि पूर्वेद्युः यः पाठः तत्र अनवयवत्वपक्षे द्वयोः दोषयोः विचारः सम्पन्न एव। अतः अद्यतने पाठे अयम् आद्यः दोषः। कथं? यक्स्वरश्च न सिद्ध्यति, गीर्यते स्वयमेव, पूर्यते स्वयमेव, अचः कर्तृयकी इत्येषः स्वरः न प्राप्नोति रेफेण व्यवहितत्वात्। गीर्यते स्वयमेव, पूर्यते स्वयमेव इति। गुरुनिकरणे इत्यस्मात् धातोः कर्मकर्तरि वर्तमाने नाम कर्मणः एव कर्तृत्वेन विवक्षा यत्र भवति तत्र कर्मकर्तरि प्रयोगः। यथा तण्डुलः पच्यते स्वयमेव तद्वद् गीर्यते स्वयमेव इत्यत्रापि। गुरुधातोः कर्मकर्तरि वर्तमाने लटि प्रथमपुरुष एकवचने गीर्यते इति रूपम्। अत्र गुरु धातुः लट् प्रथमपुरुष एकवचने त आदेश टित आत्मनेपदानां टेरे इति सूत्रेण
तेः अकारस्य स्थाने एकार आदेशः गृ ते इति स्थिते सार्वधातुके यक् इति सूत्रेण यक् विकरणः ककार सर्वमन्दलोपे गृ य ते रूत इद्धातो इति सूत्रेण ऋकारस्य स्थाने ईकारे रपरत्वे गिर् य ते रोरुपधाय दीर्घे सूत्रे निकारस्य दीर्घे कृते गीर्यते एवं पूर्यते इत्यत्रापि केवलम् एकस्मिन्नेव सूत्रे भेदः अत्र रूत इद्धातोः इति सूत्रेण ऋकारस्य स्थाने इकारः भवति पूर्यते इत्यत्र तु उदोष्ठ्यपूर्वस्य इति सूत्रानुसारेण ऋकारस्य स्थाने उकारः भवति एतावानेव भेदः अन्या प्रक्रिया सर्वापि समाना इदानीं गीर्यते पूर्यते इत्यत्र यः रेफः प्रवृत्तः न उरण्डपरः इति रेफस्य अनवयवत्वपक्षे अचः कर्तृयकि इति सूत्रं तेन सूत्रेण अत्र आद्युदात्तः स्वरः इष्टः सः न स्यात् कुतः इत्युक्ते उपदेशे अजन्तानां धातूनां कर्तृयकि परे आदिः उदात्तः वा भवति इति तत्सूत्रार्थः इदानीं नाम उपदेशे अजन्तः यो धातुः तस्मात् धातोः कर्तरि यकि परे पूर्वं विद्यमानः तत्र न वस्तुतः गीर्यते इत्यत्र ईकारः उदात्तः भवति इति उदात्तस्वरः इष्टः किन्तु इदानीं किं जातं यदा रेफः अत्र प्रवृत्तः नाम गी इति वर्तते यते इति वर्तते मध्ये इदानीं कृतः रेफः अवयवः न भवति इति हेतोः अजन्तस्य धातोः यक् प्रत्ययस्य च मध्ये व्यवधायकः भवति अयं रेफः इति हेतोः अत्र अयं स्वरः न स्यात् अजः कर्तृ सूत्रेण विहितः आद्युदात्तस्वरः न स्यात् इति दोषः किन्तु अयं दोषः झटिति वारितः भोः स्वरविधौ व्यञ्जनमविद्यमानवत् इत्येका परिभाषा वर्तते स्वरविधौ नाम स्वरे कर्तव्ये उदात्ते वा अनुदात्ते वा स्वरिते वा कर्तव्ये व्यञ्जनं विद्यमानमपि अविद्यमानवत् भवति एतावत् किं जातं भवता किमुक्तम् अत्र रेफः व्यवधायकः अस्ति इति किन्तु तस्य अविद्यमानवद्भावे नाम अस्ति यद्यपि किन्तु नास्तीव भवति चेत् तर्हि अजन्तः अत्र वर्तते एवं यक्परत्वम् अस्ति इति हेतोः अजः कर्तृक इति सूत्रेण आद्युदात्तस्वरस्य प्रवृत्तौ नास्ति किञ्चित् बाधकम् इति अनवयत्वपक्षे यक्स्वरः न प्राप्नोति इति यः दोषः स च वारितः एव अनन्तरं द्वितीयः दोषः अनवयत्वपक्षे पूर्वमुक्तं द्वितीयः दोषः इत्युक्ते अद्यतने पाठे अभ्यस्तस्वरश्च न सिद्ध्यति माहि स्मते पिपरुः माहि स्मते बिभरुः अभ्यस्तानामादुदात्तो भवति अजादौल्लसार्वधातुके इत्येष स्वरः न प्राप्नोति रेफेण व्यवहितत्वात् प्रायः पूर्वदेव प्रक्रिया इदानीम् अत्र माहि स्मते पिपरुः माहि स्मते बिभरुः इति पिपरुः इत्यत्र प्रक्रिया बिभरुः इत्यत्र प्रक्रिया इदानीं द्रष्टव्या प्रू पारणपूर्णयोः इति दीर्घऋकारान्तोऽयं धातुः जुहोत्यादिगणे पठितः अस्मात् धातोः लङ् लकारे प्रथमपुरुषबहुवचने झि आदेशे कर्तरि शप् जुहोत्यादिभ्यः श्लुः इति सूत्रेण शपः श्लु श्लौ इति सूत्रेण धातोः द्वित्वम् एतावत् इदानीं किं जातं प्रू प्रू झि इति वर्तते इदानीम् अर्तिपिपर्त्योश्च इति सूत्रं तेन सूत्रेण अभ्यासे ऋकारस्य इत्वं भवति तथा च किं जातं ऋ स्थानीकारः रपरो भवति पिर् इति जातं तत्र पुनः हलादिशेष इति सूत्रेण रेफस्य लोपे
पिप्रु झि सिजभ्यस्त विधिभ्यश्च इति सूत्रेण झै स्थाने जुस् आदेशो भवति। ततः जुसि च इति सूत्रेण गुणे कृते नाम प्रु इत्यत्र ऋकारस्य गुणः अकारः रपरो भवति पर उस् पिपरुस् वृत्ते विसर्गे च पिपरुः इत्यभीष्टं रूपम्। इदानीम् अभ्यस्तानामादिरुदात्तः इति सूत्रम्। अनिटि अजादौ लसार्वधातुके परे अभ्यस्तानाम् आदिः उदात्तः इति सूत्रार्थः। किञ्चित् जागरूकता एव लोक्यताम्। इदानीम् अनिटि अजादौ सार्वधातुके परे इत्युक्ते झै स्थाने जुस् यदा आगतः तत्र जकारस्य अनुबन्धलोपे उस् इति वर्तते। अयम् अजादिः प्रत्ययः सार्वधातुकप्रत्ययः लकारसम्बन्धी च। अतः इट् नास्ति। एतावत् इड् भिन्ने अजादौ लसार्वधातुके परे अस्ति इदन्निमित्तम्। अभ्यस्तानाम् आदिः अभ्यस्तं नाम उभे अभ्यस्तं षाष्ठदित्वप्रकरणे ये द्वे विहिते उभे ते समुदिते अभ्यस्तसंज्ञे स्तः इति नाम पिप्पर् इति समुदायः यः वर्तते अस्य अभ्यस्तसंज्ञा। अस्मिन् अभ्यस्ते आदिः इत्युक्ते अभ्यासे विद्यमानः यः इकारः पूर्वाभ्यासः तत्र यः इकारः तस्य उदात्तस्वरः इष्टः। यथा ये ददति प्रिया वसु इति कश्चन मन्त्रः। अत्र ददति इति वर्तते। पूर्ववत् अति इति अजादिप्रत्ययः परः वर्तते। अभ्यासे दकारोत्तरवर्ती यः अकारः वर्तते तस्य अकारस्य अभ्यस्तानामादिरुदात्त इति सूत्रेण आद्युदात्तस्वरः भवति। एवं पिपरुः इत्यत्रापि अभ्याससम्बन्धिनः इकारस्य अयं स्वरः इष्टः। किन्तु मध्ये रेफस्य व्यवधानं वर्तते। अयञ्च रेफः अवयवः न भवति अनवयत्वपक्षे। अतः यद्यपि अभ्यस्तस्य परः भवति अजादिः लसार्वधातुकप्रत्ययः उस् इति, किन्तु तत्र मध्ये नाम अभ्यस्तस्य अजादिलसार्वधातुकस्य मध्ये अयं रेफः अस्ति व्यवधायकत्वेन अस्ति इति हेतोः अभ्यस्तानाम् आदिरुदात्त इति सूत्रेण विहितः आद्युदात्तस्वरः न प्राप्नोति इत्याक्षेपे जाते पूर्वोक्तया रीत्या स्वरविधौ व्यञ्जनमविद्यमानवत् इति। यथा गीयते पूर्यते इत्यत्र इयमेव परिभाषा स्वीकृता। नाम स्वरविधायकेषु सूत्रेषु व्यञ्जन नाम हल् विद्यमानोप अविद्यमानवद् भवति इत्युक्तत्वात् तत्र रेफः व्यवधायकत्वेन नास्ति इव। यदा नास्ति इव वर्तते तर्हि अजादिलसार्वधातुकप्रत्ययः परः अस्ति इति हेतोः अत्र अभ्याससम्बन्धिनः इकारस्य आद्युदात्तस्वरः सिद्ध्यत्येव इति हेतोः अयं दोषः वारितः। तृतीयः दोषः। इदानीं जाग्रत्या पश्यामः दोषद्वयं प्रदर्शितं किन्तु दोषद्वयमपि वारितं। दोषद्वयवारणे निमित्तम् एकमेव। किं तत् इत्युक्ते स्वरविधौ व्यञ्जनम् अविद्यमानवत् इति परिभाषा। इदानीं तृतीयः दोषः। हलादिशेषश्च न सिद्ध्यति ववृते ववृधे अभ्यासस्येति हलादिशेषः न प्राप्नोति। इदं प्रसिद्धमेव। हलादिशेषः अभ्यासस्य आदिः हल् शिष्यते अन्यो हलो लुप्यन्ते। यथा बभूव पपाच जगाम इत्यादिषु सर्वत्रापि हलादिशेषस्य प्रसक्तिः वर्तते। सम्प्रति ववृते वृतुवर्तने एवं वृद्धौ एकं स्वीकुर्मः। वृतुवर्तने इति आत्मनेपदे अयं धातुः। परोक्षलिट्सूत्रे लिट् लकारे लकारस्य स्थाने त आदेशे लिटस्तजयो रेशरेच इति सूत्रेण त इत्यस्य स्थाने एष् आदेशे शकारस्य अनुबन्धलोपे वृत् ए इति स्थिते लिट् धातोरनभ्याससूत्रेण धातुः द्वित्वं वृत् वृत् ए
हलादिशेषः वृ वृतु ए पूर्वोऽभ्यास प्रथमस्य खण्डस्य अभ्यासं गे इदानीम् उरत् इति सूत्रेण ऋकारस्य स्थाने अकारादेशो भवति सचरपरः भवति वर् वृत् ए एवमेव वृद्धु इत्यत्र वृद्धु इत्यत्रापि वृद्धु लिट् वृद्धु ता वृद्धु ए द्वित्वं वृद्धु ए हलादिशेषः वृद्धु ए उरत् अभ्यासैर्वर्णस्य स्यात् रपरो भवति वर् वृद्धु ए इति स्थिते अत्रापि हलादिशेषः इति सूत्रेण रेफस्य लोपः वक्तव्यः किन्तु कः अर्थः अभ्यासस्य आदिः हल् शिष्यते अन्ये हलो लुप्यन्ते इत्युक्ते अभ्यास अवयवत्वेन ये हलः सन्ति तेषां हलां मध्ये आदिः हल् शिष्यते अन्ये हलो लुप्यन्ते कस्य अन्ये हलः लुप्यन्ते अभ्यासस्य अवयवभूतस्य इदानीं यदा रेफः अनवयवः अभ्यासस्य अवयवः एव न भवति इति हेतोः अस्य रेफस्य लोपः न स्यात् इति तृतीयः दोषः चतुर्थः दोषः विसर्जनीयस्य प्रतिषेधो वक्तव्यः नार्कुटः नार्पत्यः खरवसानयोर्विसर्जनीयः इति विसर्जनीयः प्राप्नोति खरवसानयोर्विसर्जनीयः खरि अवसाने च पदान्तस्य रेफस्य विसर्जनीयः इति सूत्रार्थः इदानीं नार्कुटः इति वर्तते अत्र विसर्जनीयः प्राप्नोति तस्य प्रतिषेधः वक्तव्यः इति कथम् इत्युक्ते वस्तुतः नृकुटः इति कश्चन पुरुषः नृपतिः इति कश्चन पुरुषः इदानीम् एकैकं पश्यामः नृकुटस्य अपत्यं पुमान् इत्यस्मिन् अर्थे तस्यापत्यमिति सूत्रेण अण् प्रत्ययः क्रियते नृकुट अ तद्धिते श्वचामादि इति सूत्रेण ऋकारस्य वृद्धिः आदिवृद्धिः आकारः स च आकारः रपरो भवति नार्कुट अ यस्येति चकारलोपे नार्कुट अ नार्कुट सुप्रत्ययत्रिसर्गे च नार्कुटः नृकुटस्य अपत्यं पुमान् नार्कुटः एवं नृपतिः इति तस्य अपत्यं पुमान् इत्यस्मिन् अर्थे दित्यादित्यपत्युत्तरपदान्यः इति सूत्रम् अत्र पति इति उत्तरपदं वर्तते इति हेतोः अनेन सूत्रेण अपत्यार्थे ण्य प्रत्ययः नकार संबन्धलोपे नृपति य पूर्ववत् तद्धिते श्वचामादि सूत्रेण ऋकारस्य वृद्धिः आकारः रपर भवति नार्पति य यस्येति चकारलोपे नार्पत्य सुपि वृत्तसर्गे च नार्पत्यः इति इदानीम् अत्र खरवसानयोर्विसर्जनीयः इति सूत्रानुसारेण रेफस्य विसर्गः प्राप्नोति तस्य प्रतिषेधः वक्तव्यः इति कथम् इत्युक्ते यदा अयम् अनवयवः जातः तर्हि अयं दोषः विसर्गः उभयत्रापि नार्कुटः इत्यत्र रेफस्य नार्पत्यः इत्यत्र रेफस्य तत्र विसर्गः प्राप्नोति तस्य प्रतिषेधः वक्तव्यः इति चतुर्थः दोषः पञ्चमः दोषः यथा प्रत्ययाव्यवस्था च प्रत्ययस्य अव्यवस्था प्रत्ययाव्यवस्था पूर्वं न व्यवस्था अव्यवस्था प्रत्ययस्य अव्यवस्था प्रत्ययाव्यवस्था इति नै तत्पुरुषगर्भितषष्ठी तत्पुरुषोऽयम् प्रत्यये व्यवस्थान प्रकल्पते किरतः गिरतः रेफोऽप्यभक्तः प्रत्ययोऽपि तत्र व्यवस्थान प्रकल्पते किरतः गिरतः कुरुविक्षेपे इति धातुः गुरुनिगरणे पूर्वमागतमेव कुरुविक्षेपे तुदादिगणे पठितः अयं धातुः तस्मात् धातुः वर्तमाने लट् प्रथमपुरुषद्विवचने तस् इदानीं कृ तस् इति वर्तते तुदादिभ्यः शः शविकरणः मध्ये कृ श तस् षकारसंबन्धलोपे कृ अ तस् अत्र वस्तुतः इदानीं
कृ तस् इति वर्तते विकरणः तिष्ठतु अत्र ऋतैधातुसूत्रेण ऋकारस्य इत्वे रपरत्वे च किर् परत्वात् इत्वं रेफः धात्वयवः न भवति इति हेतुः विकरणः न स्यात्। इदानीं विकरणः केन सूत्रेण कर्तव्यः तुदादिभ्यः नाम तुदादिगणपठितेभ्यः धातुभ्यः श इति विकरणः भवति सार्वधातुके प्रत्यये परे तत्सार्वधातुकप्रत्ययः इदानीं धातोः परत्वेन विकरणः कर्तव्यः किन्तु यदा ऋतैधातुसूत्रेण इत्वं कृतम् अत्र रपरश्च जातः अयं च अनवयवः तर्हि धातोः परः अयं नास्ति इति हेतोः धातोः परत्वेन उक्तं कुतः रेफः व्यवधायकः अस्ति इति हेतोः विकरणः न स्यात्। धातोः पर एव हि सः भवतु आदौ विकरणं कुर्मः इत्युक्ते विकरणे सति तेन व्यवधानात् इत्थं न प्राप्नोति अयमेव क्लेशः। आदौ विकरणं कुर्मः इत्युक्ते विकरणः क्रियते चेत् ऋतैधातोः इति इत्थं न स्यात् तेन व्यवधानात् एतावत् किं जातं प्रत्ययस्य व्यवस्था अत्र न प्राप्नोति इति पञ्चदोषाः उक्ताः अनवयत्वपक्षे अस्मिन् पाठे किन्तु आद्यौ द्वौ दोषौ अनुक्तौ स्वरसम्बन्धिनौ त्रयः अवशिष्टाः अतः अयं पक्षः त्यक्तः। इदानीं किञ्चित् पूर्वतनं पाठं प्रति गत्वा आलोचयामश्चेत् पूर्वतने पाठे द्वौ दोषौ उक्तौ तत्र एकः दोषः वारितः एकः अवशिष्टः अस्मिन् पाठे पञ्चदोषाः उक्ताः तत्र द्वौ वारितौ त्रयः अवशिष्टाः एतावत् पूर्वतने पाठे अवशिष्टः एकः दोषः अस्मिन् पाठे अवशिष्टाः त्रयः दोषाः मिलित्वा चत्वारः दोषाः अत्र सन्ति इति हेतोः अनवयत्वपक्षः भाष्यकारैः त्यक्तः। तर्हि पूर्वान्तत्वपक्षं स्वीकुर्मः नाम अयं रेफः यः भवति पूर्वान्तः भवति इति स्वीकुर्मश्चेत् पूर्वान्ते र्ववधारणं विसर्जनीय प्रतिषेधो यक्स्वरश्च इति यदि पूर्वान्तः रोरवधारणं कर्तव्यं रोः सुपि रोरेव सुपिनान्यस्य सर्पिषु धनुष्यिहमा भूद्गीर्षु पूर्षु पूर्वान्ते रोर्ववधारणम् इत्युक्तं र्ववधारणम् इत्युक्तं नाम रु अवधारणम् इको इनिचे यणादेशे कृते वकारे कृते यणादेशे र्ववधारणं रु अवधारणं रोः अवधारणं नाम रोः एव इति निश्चयः इत्यर्थम्। इदानीम् एते दोषाः त्रायान्ति रोः अवधारणं विसर्जनीय प्रतिषेधः यक्स्वरश्च इति त्रयः दोषाः आयास्यन्ति पूर्वान्तत्वे। इदानीम् आद्यः दोषः विचार्यते यदि पूर्वान्तः रोः अवधारणं कर्तव्यं रोः सुपि चतुर्षु इति रूपं वर्तते अत्र चतुर्षु इति स्थिते सप्तमी बहुवचने खरवसानयोर्विसर्जनीय इति सूत्रेण तत्र रेफस्य विसर्गः प्राप्तः तत्र नियामकं भवति न विसर्गः वारिणि तदर्थं रोः सुपि सप्तमी बहुवचने रोरेव विसर्गः स्यात् चतुर् इत्यत्र यः रेफः वर्तते अयं तु प्रातिपदिकघटकः रेफः न तु रु इति हेतोः अत्र विसर्गः न भवति चतुर्षु इत्येव भवति इति एतावता चतुर्षु इत्यत्र खरवसाने विसर्जन सूत्रणीयः विसर्गः प्राप्तः तस्य नियामकं भवति रोः सुपि अत्र सुपि इत्युक्ते सप्तमी बहुवचनं ङि वो सुप् सुपि परे नाम सप्तमी बहुवचने सुप्रत्यये परे खरवसाने विसर्जन सूत्रणीयः विसर्गः उक्तः सः रोः एव स्थाने भवति इति कथनेन रेफः यः भवति तस्य तु न भवति इति। सर्पिषु धनुषु इत्यत्र तु भवति कथमित्युक्ते सर्पिस् धनुस् सकारस्थाने ऋत्वं भवति बहुवचने सुपि इदानीं बहुवचन सुप्रत्ययः परः वर्तते अयं रु इति वर्तते सकार अतः अत्र तु विसर्गः भवति अनन्तरं विसर्गस्य स्थाने षत्वं भवति सर्पिषु धनुषु इति। गीर्षु इत्यत्र न विसर्गः कुतः
रेफस्य ऋत्वाभावात्। अतः पूर्वान्तत्वपक्षे गीर्षु इत्यत्र प्राप्तः यः विसर्गः तस्य विसर्गस्य वारणाय रोः एव इत्यवधारणं कर्तव्यमस्ति इति एकः दोषः। अन्यथा अनवयवत्वपक्षयं दोषः नास्ति इति चेत् सिद्धान्ती वदति सत्यं भोः किन्तु परादित्वेपि अवधारणं कर्तव्यमेव चतुर्षु अर्थं। तत्रापि चतुर्षु इत्यत्र यदि रेफः परावयवः इत्युच्यते तत्र अयं दोषः परादित्वपक्षेपि अस्त्येव इति। एतावता अयं दोषः सम्प्रति अवशिष्टः इव नास्ति शङ्का। पूर्वान्तत्वे द्वितीयः दोषः अस्ति विसर्जनीयस्य च प्रतिषेधो वक्तव्यः नार्कुटः नार्पत्यः करवसाने विसर्जनीति विसर्गः प्राप्नोति। परादावपि विसर्जनीयस्य प्रतिषेधो वक्तव्यः नार्कल्पिः इत्येवमर्थं कल्पि संघातभक्तोऽसौ नोत्सहते अवयवस्य पदन्ततां विहन्तमिति विसर्जनीयः प्राप्नोति। पूर्वदेव प्रक्रिया नार्कुटः नार्पत्यः नृकुटस्य अपत्यं पुमान् नृपतेः अपत्यं पुमान् नार्कुटः। यदि पूर्वान्तत्वपक्षः स्वीक्रियते नार् इति रेफः पूर्वस्य अवयवः न अन्तावयवः भवति चेत् खर्वसानयोर्विसर्जनीयः खरि अवसाने च परे पदान्तस्य रेफस्य विसर्गः भवति इति हेतोः अत्र विसर्गः प्राप्नोति। तस्य विसर्गस्य प्रतिषेधः वक्तव्यः इति दोषः। सिद्धान्तेन उच्यते रे परादावपि विसर्जनीयस्य प्रतिषेधः वक्तव्यः। कथमित्युक्ते नार्कुटः इत्यत्र यदि अयं रेफः परादि भवति कुट इत्यत्र तदवयवः भवति तदानीमपि अयं विसर्गः प्राप्नोत्येव तत्र प्रतिषेधः वक्तव्य एव। कुतः इत्युक्ते अत्र कथञ्चित् दोषवारणेपि नार्कल्पिः इत्येवमर्थं। कुतः इत्युक्ते कल्पितपदसङ्घातभक्तः नाम समुदायभक्तः समुदावयवः असौ रेफः नोत्सहते अवयवस्य पदान्ततां विहन्तुमिति कृत्वा अवश्यं विसर्जनीयः प्राप्नोति इति। एतावता द्वितीयः दोषः अयं स्थितः अस्ति पूर्वान्तत्वपक्षे। तृतीयः दोषः यक् स्वरश्च न सिद्ध्यति गीर्यते स्वयमेव पूर्यते स्वयमेव अचः कर्तृयकी तेष स्वरः न प्राप्नोति नैष दोषः उपदेशे इति वर्तते। यक्स्वरश्च न सिद्ध्यति इत्यंशः अनवयवत्वपक्षेऽपि उक्तः स्मर्यतां किञ्चित् एषैव प्रक्रिया। किन्तु तदानीं तु अनवयवत्वपक्षः सम्प्रति पूर्वान्तत्वपक्षः। इदानीं गीर्यते पूर्यते पूर्वमुक्तं कर्मकर्तृप्रक्रिया अचः कर्तृयकी इति सूत्रेण अत्र उपदेशे अजन्तानां कर्तृयकपरे आदिः उदात्तः भवति इति उदात्तस्वरः अत्र न प्राप्नोति। कथं न प्राप्नोति इत्युक्ते यदा पूर् इत्यत्र रेफः अवयवः भवति तर्हि दोषः। कथमित्युक्ते अजन्तत्वं नास्ति। उपदेशे अजन्तानां कर्तृकपरे आदिः उदात्तः रेफस्य पूर्वान्तत्वे अजान्तत्वाभावः तेन स्वरस्य अनापत्तिः इति दोषः। किन्तु अयं दोषः वारितः। कथम् इत्युक्ते ताश्चनुदात्तेऽङ्गिल्लसार्वधातुकमनुदात्तह्निहोः इति सूत्रं। तस्मात् सूत्रात् उपदेश इति पदस्य अनुवृत्तिः क्रियते। तथा च उपदेशे अजन्तः यः धातुः तत्र कर्तृयकि परे स्वरः प्रवर्तते इत्यर्थः। अतः रेफस्य अनन्तरं रेफे कृते सति अजन्तत्वाभावेपि कृ प्रू इति धातुद्वयम् उपदेशे अजन्तमेव इति हेतोः स्वरसिद्धौ नास्ति किञ्चित् बाधकम् इति। एतावता तृतीयः दोषः वारितः। एतावता किं सम्पन्नं पूर्वान्तत्वपक्षे त्रयः दोषाः उक्ताः। तृतीयः दोषस्तु सर्वात्मना निवारितः निस्सन्दिग्धं निवारितः। द्वौ दोषौ अवशिष्टौ किन्तु इमौ द्वौ दोषौ परादित्वपक्षेऽपि आगतौ इति हेतोः परादित्वपक्षे आहत्य अग्रे आगमिष्यति। तत्पक्षस्य आश्रयेणापेक्षया अयमेव पक्ष आश्रयितुं शक्यते।
द्वयोः दोषयोः निवारणार्थं वचनं किमपि स्वीक्रियते तेन दोषो वारयिष्यते इति अग्रे अयमेव पक्षः सिद्धान्तत्वेन स्वीकरिष्यते। भवतु तर्हि पूर्वान्तत्वपक्षस्य दुष्टत्वात् परादित्वपक्षं स्वीकुर्मः। एतावता अनवयत्वपक्षः त्यक्तः, पूर्वान्तत्वपक्षोऽपि त्यक्तः, तर्हि परादित्वपक्षं स्वीकुर्मः इति। वार्तिकमत्र वर्तते परादौ अकारलोपौत्वपुक्प्रतिषेधश्चन्युपधाह्रस्वत्वमिटो व्यवस्थाभ्यासलोपोऽभ्यस्ततादिस्वर् दीर्घञ्च इति। यदि परादिः अकारलोपः प्रतिषेध्यः कर्ता हर्ता अतो लोपः आर्धधातुकी त्यकारलोपः प्राप्नोति। अत्र नवदोषाः सन्ति परादित्वपक्षे। कथम्? अकारलोप औत्व पुक् प्रतिषेध चङ्युपधाह्रस्वत्व इटो व्यवस्था अभ्यासलोप अभ्यस्तस्वर तादिस्वर दीर्घत्वञ्च इति। अत्र अकारलोपौत्वपुक्प्रतिषेधः इत्यत्र अकारस्य लोपः अकारलोपः, अकारलोपश्च औत्वञ्च पुक्च अकारलोपौत्वपुकः अकारलोपौत्वपुकां प्रतिषेधः अकारलोपौत्वपुक् प्रतिषेधः द्वन्द्वान्ते श्रूयमाणं प्रत्येकमभिसम्बध्यते। अकारलोपप्रतिषेधः औत्वप्रतिषेधः पुक् प्रतिषेधः इत्येवं रीत्या तत्र वक्तव्यं। भवतु सम्प्रति परादित्वपक्षे अकारलोपादयः नवदोषाः प्रोक्ताः। आद्यः दोषः एवमस्ति, कर्ता हर्ता इति। अत्र दोषः यथा अतो लोपः इति सूत्रम्। सिद्धान्ते आर्धधातुकोपदेशकाले यदकारान्तं तस्य अकारस्य लोपः स्यात् इति। यथा गणयति, गण संख्याने इति धातुः अदन्तोऽयं धातुः। अस्माद् धातोः चुरादित्वात् निच् प्रत्ययः यदा क्रियते तस्य आर्धादिकत्वम् आश्रित्य अतोऽपि सूत्र नकारस्य लोपः क्रियते। गण इ गणि लटि तिपि शपि गुणे अयादेशे च गणयति इति। एतावत् अतोलोपि सूत्रस्य उदाहरणं गणयति। सम्प्रति कर्ता इत्यत्र कुरी धातोः नुल् तृजो सूत्रेण तृच् प्रत्ययः चकार सन्दर्भे कुरु तृ। सार्वधातुकार्धसूत्रेण गुणः क्रियते, ऋकारस्य गुणे अकारः रपरो भवति कर्तृ। अनन्तरं सुप्रत्यये शब्दाधिकारप्रक्रियायां कर्ता एवमेव हर्ता इति सिद्ध्यति। इदानीं परादित्वपक्षे नाम अत्र कर् इत्यत्र वर्णरपसूत्रानुसरणीयः रेफा प्रवृत्तः परादिः भवति इत्युक्ते तृ इत्यस्य भवति इत्युच्यते चेत् क इति ह्रस्व अकारान्तः धातुः सम्पन्नः। तथा च यथा गणयति इत्यत्र गणित अकारान्तः धातुः वर्तते हेतोः अतोलोपि सूत्रेण यथा लोपः प्रवृत्तः एवं क इति अकारान्तोऽयं धातुः वर्तते हेतोः अत्रापि अतोलोपि सूत्रेण अकारलोपः प्राप्नोति। तस्य निषेधः वक्तव्यः भवति इति आद्यः दोषः। भोः आर्धध उपदेशे इति पदम् अत्र न वर्तते, अतः दोषो नास्ति। सत्यं भोः यद्युपदेशे इति वर्तते नाम आर्धधातुक उपदेशकाले यदकारान्तमित्युक्ते गणयति इत्यत्र गण इति उपदेशावस्थायाम् अकारान्तं, कर्ता इत्यत्र तथा नास्ति। उपदेशावस्थायां सः ऋकारान्तः, हर्ता इत्यत्र उपदेशावस्थायां ऋकारान्तः, अकारान्तः नास्ति। यतः उपदेशावस्थायां यः अकारान्तः तत्रैव अयं लोपः भवति, अन्यत्र तु नास्ति इति। तदुपरि आक्षेपः यद्युपदेशे इति वर्तते धिनुतः कृणुतः अत्र न प्राप्नोति, न उपदेशग्रहेण प्रकृतिरभिसम्बध्यते, किं तर्हि आर्धधातुकम् अभिसम्बध्यते, आर्धधातुकोपदेशे यदकारान्तम् इति। अयमाशयः धिन्विकृण्वो रच इति सूत्रम्। धिवि कृवि प्रीणने इति धातुः। अत्र अस्माद् धातोः वर्तमाने लटि
प्रथमपुरुष द्विवचने तस् प्रत्यये स्वादिभिष्णुः श्नुविकरणे धिव नु तस् इदानीं धिन्विकृण्डोरचैति सूत्रेण वकारस्य स्थाने अकारादेश प्रवर्तते तस्य नाम धि अ कृ अ इति सम्पन्नम् अत्र अतोरभि सूत्र अकारस्य लोभः कर्तव्यः किन्तु भवता किमुक्तम् उपदेशावस्थायां यः अकारान्तः धातुः भवति यथा गणसंख्यानि धातुः तद्वत् यत्र उपदेशावस्थायाम् अकारं तत्रैव इत्युक्ते तर्हि धिव इति इदानीम् अकारान्तं वर्तते उपदेशावस्थायाम् अकारान्तो नास्ति इति हेतोः अत्र विद्यमानस्य अकारस्य लोपः न स्यात् उपदेश इति वर्तते उपदेशग्रहणेन धातु संबंधः नास्ति आर्धधातुक संबद्धमिदम् इति न उपदेशग्रहणेन आक्षेपः यद्युपदेश इति वर्तते धिनुतः कृणुतः अत्र न प्राप्नोति इति चेत् भोः उपदेशग्रहणेन प्रकृतिः न अभिसंबध्यते नाम उपदेशावस्थायाम् अकारान्तो यो धातुः इति न किं तर्हि आर्धधातुक उपदेशकाले उपदेशपदस्य आर्धधातुके अन्वयः न तु उपदेशे यः धातुः इति नास्ति तदेव आर्धधातुकं सम्बध्यते आर्धधातुकोपदेशकाले यदकारान्तम् इत्येवं रीत्या उच्यते तत्रैव भवति अत्र तु नास्ति इत्थं परादित्वे अयम् आद्यः दोषः यः प्राप्तः सः वारितश्च यद्यपि दोषः प्राप्तः किन्तु अयं दोषः वारितः इदानीं द्वितीयः दोषः तद्वारणञ्च औत्वम् इति औत्वञ्च प्रतिषेध्यं चकार जहार आत औणलः इत्यौत्वन्न प्राप्नोति नैष दोषः निर्दिश्यमानस्यादेशा भवन्ति इत्येवं न भविष्यति यस्तर्हि निर्दिश्यते तस्य कस्मान्न भवति इति चेत् रेफेण व्यवहितत्वात् इति अत्र आत औणलः इति सूत्रम् आदन्ताद्धातोः परस्य नलः औ स्यात् यथा बभौ पपौ पा पाने भा दीप्तौ अत्र पा पाने परोक्षे लिट् लिटः स्थाने तिप् तिप्तस् इत्यादिना परस्मैपदानाम् इत्यादिना सूत्रेण ती स्थाने नल् अनन्तरं द्वित्वादिकार्यं करीते अभ्यासकार्यं च करीते पपा नल् इति स्थिते नल् स्थाने औ आदेशे कृते पपौ एवमेव भादीप्तौ धातुः बभौ इति इदानीं परादित्वपक्षे दोषः चकार जहार इत्यत्र कथमित्युक्ते डुक्रीकरणे धातुः कृ लिट् तिप् नल् पूर्ववत् द्वित्वम् अभ्यासंज्ञा कुहोश्चुः चकृ अ अचोगिणी सूत्रेण ऋकारसुवृद्धि आकारः स च रपरो भवति चकार अ योजने चकार एवमेव जहार इत्यत्र अत्र अयं रेफः यदि परादिः नाम नलः अवयवः भवति चेत् रेफः तत्र गतः तर्हि अत्रापि चका इति आकारान्तं वर्तते आत औणलः इति सूत्रेण अवश्यम् अत्र औत्वं प्राप्नोति बभौ पपौ इत्यत्र इव इत्याक्षेपः भोः अयमाक्षेपः अस्माभिः वारयितुं शक्यते नैष दोषः कथम् इत्युक्ते निर्दिश्यमानस्यादेशः भवन्ति इत्युक्तं तत्र नलः औ आदेशः इत्युक्तम् अत्र तु नल् इति नास्ति किं तर्हि वर्तते रा इति वर्तते इति हेतोः निर्दिश्यमानस्यादेशः भवन्ति इत्येवं न भविष्यति भवतु तर्हि नल् वर्तते किल रेफस्य मास्तु नल् अस्ति किल तस्य वादेशो भवतु इति चेत् तावत् न ज्ञायते वा रेफेण व्यवहितत्वात् रेफस्य मध्ये व्यवधानमस्ति इति हेतोः अत्र चकार जहार इत्यत्र भवता यः दोषः प्रदर्शितः नलः स्थाने औत्वं प्राप्नोति इति अयं दोषः वारयितुं शक्यते एव इति द्वितीयोऽपि दोषः वारितः अनन्तरं तृतीयः दोषः पुक्च प्रतिषेध्यः कारयति हारयति आतां पुक् इति पुक् प्राप्नोति इति नाम वस्तुतः
पुगागम विधायकं सूत्रमियं वर्तते अर्ति ह्री व्ली री क्नोयि क्ष्मायि यातां पुङ्णौ निच् प्रत्यये परे अर्ति वृधातुः ह्री धातुः व्ली धातुः री कुनुयि इत्येवं यथा पुगागमे कृते सति अर्ति वृधातोः अर्पयति ह्री धातोः ह्रेपयति व्ली धातोः व्लेपयति एवं री धातोः रेपयति क्नु धातोः क्नोपयति क्ष्मायि धातोः क्ष्मापयति आकारान्त धातुः इत्युक्ते दापयति इति इदानीम् आकारान्त धातुः डुदायि दाने दा तस्मात् निच् परते कृते दा इ अनेन सूत्रेण पुगागमे कृते स्थिति दापु इ दापि लटि तिपि शपि गुणे अयादेशे च दापयति इति भवति सम्प्रति कर्तुं प्रेरयति कारयति हर्तुं प्रेरयति हारयति प्रक्रिया पूर्वदेव कुरु निच् अचोगणि सूत्र वृद्धिः आकारः रपरो भवति कार लट् कार इ लट् कारी लट् कारी ति कारी शप्पुति नाम कारी आति गुणे अयादेशे च कारितेमेव हारयति अयं रेफः यदि परादिः भवति तर्हि का इति आकारान्तः धातुवर्तिति हेतोः यथा दापयति इत्यत्र आदन्तत्वमाश्रित्य पुगागमः कृतः इदानीं का इति आकारान्तः हा इति आकारान्तः इति हेतोः अत्रापि पुगागमः प्राप्नोति अयं दोषः तदवस्थः पूर्वं दोषद्वयं वारितं परादित्वपक्षे अयं तु दोषः वारयितुं न शक्यते चतुर्थः दोषः चङ्युपधाहरस्वत्वं च न सिद्ध्यति अचीकरतु अजीहरत् नौ चङ्गुपधाय हरस्विति हरस्वत्वं न प्राप्नोति अत्र आदौ नौचङ्ग्युपधाय हरस्वः इति सूत्रस्य उदाहरणं पश्यामः अचीकमत कथम् इत्युक्ते कमुकान्तौ इति धातुः तस्मात् धातोः निच् प्रत्ययः क्रियते निङ् प्रत्ययो वा एवं कमु निङ् कमु इ तस्मात् लुङ् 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 इत्यत्र प्रथमपुरुषैकवचने त आदेशः ततः इदानीं किं जातं कमु इ त इति स्थिते भवतु अतो उपधाय सूत्रवृद्धिरपि भवति कामु इ त लुङ् लकारे च्लि विकरणः चिरुडिङि नि श्री दृसृभ्यः कर्तरि चङ् इति सूत्रेण चिलि स्थाने चङ् आदेशः विधीयते इदानीं किं जातं कामु इ अत् इति वर्तते नेरनिटि इति सूत्रेण नेः लोपः अनन्तरं चङि इति सूत्रेण धातोः वृद्धिः नाम कां कां हलादिशेषः ह्रस्वः ककाम् अनन्तरं कुहोश्चुः काक अभ्यासे चकारस्थाने चकार भवति च कां सन्वद्भावः च कामु अत् इति स्थिते इदानीं सन्वल्लघुनि च चङ् परे अनग्लोपे इति सूत्रेण सन्वद्भावः वर्तते आदौ ह्रस्वः कर्तव्यः नौचङ् विबुधारः सूत्रेण ह्रस्वः क्रियते ह्रस्वे कृते अचकमु अ त इति स्थिते इदानीं सन्वद्भावः सन्वल्लघुनि चङ् परे अनग्लोपे इति सूत्रेण सन्वद्भावः तेन इत्वं सन्निसूत्रेण इत्वं भवति दीर्घसूत्रेण दीर्घः भवति अचीकमत इति तत्र रूपं नाम नौचङ्गद्भयह्रस्व इति सूत्रस्य उदाहरणं भवति इदानीं कुरीधातोः हुरीधातोश्च ह्रस्वः इष्टः परादित्वे नाम पूर्वमुक्तं कुरुधातुः इति कुरुधातोः या वृद्धिः आकारः अयं रेफः परादिः भवति इत्युक्ते तर्हि का इति वर्तते उपधा नास्ति ह्रस्वः कदा भवति चङ्परेणौ यदङ्गं तस्य उपधायाः ह्रस्व इत्युक्ते अलोन्त्यात् पौरुपधा इदानीं रेफः पूर्वान्तः भवति चेत् तदानीम् उपधावर्णः आकारः भवति परादित्वपक्षे तु अत्र आकारोपधा नास्ति इति हेतोरवधत्वात् ह्रस्वः न स्यात्
इति अयमपि दोषः तदवस्थः। पंचमः दोषः इटश्च व्यवस्था न प्रकल्पते आस्तरितानि परिता इडपि पराधीरेफोऽपि तत्र व्यवस्था न प्रकल्पते इति। वलादेरार्धधातुकस्य इडागमः उक्तः आर्धधातुकस्य इड्वलायसूत्रेण यथा भविता इत्यादिषु। इदानीं नि उपसर्गपूर्वकात् पृ प्लवनतरणयो इत्यस्मात् धातोः आङ्पूर्वकास्त्रू धातोश्च परस्य तृचः इट् क्रियते चेत् निपरिता आस्तरिता इति इष्टं रूपं। स च इट् टित्वात् आद्यन्तवटुकसूत्रेण आद्यवयः भवति। इदानीं धातुः पृ धातुः तृ अत्र यदा गुणः क्रियते ऋकारस्य गुणे रेफः परावयवः भवति इत्युक्तं। परावयः इत्युक्ते परादिः। तर्हि इदानीं परादित्वेन इट् भवति वा परादित्वेन रेफः भवति वा इति व्यवस्था न स्यात्। प्रायः ज्ञातमेव स्यात्। तृच् प्रत्ययः वर्तते तत्रैव आद्यवयवः इडागमः भवति, तत्रैव आद्यवयवः रेफः भवति इति हेतोः कः आद्यवयवः भवति? एकः। आदिः इत्युक्ते द्वयोः आदित्वं वक्तुं न शक्यते, एकस्यैव। अतः इटः व्यवस्थायाः अनापत्तिः इति दोषः पंचमः दोषः अयं विदोषः तदवस्थ एव। षष्ठः दोषः अभ्यासलोपश्च वक्तव्यः ववृते ववृधे अभ्यासस्यैति हलादिशेषो न प्राप्नोति। अनवयोक्तपक्षे अयं दोषः उक्तः। हलादिशेष बभूव इत्युदाहरणं। नाम भू धातोः उगागमे कृते भूवु भूवु आयतस्ति तथा हलादिशेष इति सूत्रेण अभ्यासे वकारस्य लोपः यथा कृतः एवं वृतुवर्तने वृद्धौ वृद्धौ इत्यस्मात् धातोः लिट्लकारे त आदेशे ततः तस्य स्थाने लिटस्तध्योरेश्रेच एष आदेशे सर्वादेशे वृतु वृतु हलादिशेष वृवृत् अनन्तरं उरत् इति सूत्रेण अभ्यासवर्गारस्थन अकारादेशः स चरपर भवति। तस्यापि रेफस्य लोपः कर्तव्यः। किन्तु परादित्वपक्षे अयं रेफ उत्तरखण्डस्य यदा भवति तर्हि अभ्यासवयः नास्ति इति हेतोः रेफस्य लोपः न स्यात्। तथा च ववृते ववृधे इति न रेफोऽपि तत्र श्रूयेत। अतः उरदत्वस्य परादित्वे अभ्यासस्य अनवयत्वात् लोपो न स्यात्। अयमपि दोषः तदवस्थः। परादित्वे सप्तमः दोषः अभ्यस्तस्वरश्च न सिद्ध्यति माहिस्मते पिपरुः माहिस्मते बिभरुः अभ्यस्तानामादि उदात्तो भवति अजादुलसार्धाद्य स्वरो न प्राप्नोति। अनवयत्पक्षे अभ्यस्तस्वरश्च न सिद्ध्यति नाम अभ्यस्तसंज्ञानिमित्तकः यः स्वरः सः स्वरः न सिद्ध्यति परादित्वपक्षे। यथा पिपरुः पूर्वं प्रक्रयोक्तः पृ प्लवनतरणयोः जुहोत्यादिगणे अयं पठितः। ततः लङ्लकारः प्रथमपुरुषबहुवचने झि शप् विकरणः जुहोत्यादिभ्यश्लुः तस्य श्लुः अनन्तरं श्लौ इति सूत्रेण धातोः द्वित्वम् अतत्र अभ्यासे अर्तिविपर्त्योश्च इति सूत्रेण नाम पृ इत्यत्र यः ऋकारः वर्तते तस्य ऋकारस्य स्थाने अर्तिविपर्त्योश्च इति सूत्रेण इत्वं भवति अर्तिविपर्त्योश्च। अर्तिविपर्त्योः इत्यत्र पिपर्ति इति वर्तते। पिपर्ति इति स्थिपा निर्देशनम पृधातोः इत्यर्थः। तथा च इत्वं क्रियते सः इकारः रपरो भवति हलादिशेषः इति। इदानीं नाम तथा च किं भवति पिपृ झि पिपृ उस्सु जुसि च गुणे कृते पिपरु उस्सु पिपरु सर्वस्य पिपरुः। अत्र अभ्यस्तानाम् आदिः इति नाम अभ्यस्तानाम् आदिः अजादौ लसार्वधातुके प्रत्यये परे अभ्यस्तानाम् आदिः उदात्तः इत्युक्ते पूर्वमुक्तम् अभ्यासे श्रूयमाणः यः इकारः तस्य उदात्तस्वरः इष्टः। किन्तु परादित्वपक्षे नाम अभ्यासे अर्तिविपर्त्योश्च इति सूत्रेण ऋकारस्य स्थाने यः इकारः सम्पन्नः रेफः इति परावयवः इत्युक्ते उत्तरखण्डस्य भवति चेत् मध्ये व्यवधानमस्ति इति हेतोः अजादिप्रत्ययपरत्वाभावात् स्वरो न स्यात् इति दोषः
तदवस्था। इदानीम् अष्टमदोषः तादिस्वरश्च न सिद्ध्यति यथा प्रकर्ता प्रकर्तुं तादौ च नितिकृत्यतौ इत्येष स्वरो न प्राप्नोति। प्रकृतिस्वर विधायकं सूत्रमिदं सूत्रं तादौ च नितिकृत्यतौ इति। तादौ च नितिकृत्यतौ। तादौ निति तुशब्दवर्जिते कृति परे अनन्तरः गतिः प्रकृत्या इति सूत्रार्थः। उदाहरणम् अग्नेरायो नृतमस्य प्रभूतौ इति वैदिकोऽयं मन्त्रः। अत्र प्रभूतौ प्र उपसर्गपूर्वकबहुधातोः स्त्रियां क्तिन् इति सूत्रेण क्तिन् प्रत्यये कृते ककारणकरणबन्धलोपे अयं तकारादिः भवति नि। अतः तादौ निति तुशब्दवर्जिते कृतिपरे अनन्तरः गतिः इत्युक्ते प्र इत्यत्र प्रकृतिस्वरः भवति। प्रभूति इत्यत्र प्र इत्यत्र अकारस्य प्रकृतिस्वरः भवति इत्यत्र उदाहरणं। सम्प्रति प्रकर्ता प्रकर्तुम् इत्यत्र प्रपूर्वकात् डुकुरीकरणे इत्यस्मात् धातोः तृन् इति सूत्रेण ताच्छील्यार्थे तृन् प्रत्ययः भवति। तत्रापि नकारस्य अनुबन्धलोपः जाग्रतया द्रष्टव्यं कृ तृ। इदानीं सार्वधातुकार्धासूत्रेण गुणः कृतः ऋकारस्य गुणः अकारः सोऽपि रपरः भवति। अयं रेफः परादिः भवति चेत् तर्हि तादिप्रत्ययपरत्वं नास्ति इति हेतोः अत्र प्र इत्यत्र नाम गतिः प्र इत्यत्र अकारस्य अयं स्वरः अभ्यस्तस्वरः न स्यात्। कुतः परादित्वे सति रेफः तत्र व्यवधायकः अस्ति इति हेतोः अयं स्वरः न स्यात् इति अयं दोषः तदवस्था। 22। इदानीं नवमः दोषः यथा दीर्घत्वञ्च न सिद्ध्यति घीः पूः एतदृशि बहुवारम् आगतं। रेफवकारान्तस्य धातु दीर्घत्वं न प्राप्नोति इति नाम गुरुनिगरणे प्रूपलवनतरणयोः इत्यत्र ऋकारस्य स्थाने इकारः ऋकारस्थाने उकारः यदा जातः गिर्पुर् अत्र दीर्घ इष्टः किन्तु अयं रेफः यदि परादिः भवति चेत् रेफान्तत्वाभावात् दीर्घो न स्यात् इति दोषः तदवस्था। अनया रीत्या अस्मिन् पाठे विचारिताः अंशाः सन्ति। अनवयत्वपक्षे प्रदर्शितेषु पञ्चसु दोषेषु दोषद्वयं वारितं। त्रयः दोषावशिष्टा इति हेतोः सः पक्षः अनवयत्वपक्षः त्यक्तः। पूर्वान्तत्वे दोषत्रयं प्रदर्शितं तत्र एकः वारितः द्वौ दोषावशिष्टौ। परादित्वे नवसु दोषेषु दोषद्वये वारितेपि सप्तदोषाः अवशिष्टाः। अतः पूर्वान्तत्वपक्षे भाष्यकारसम्मतः। इदानीं यद्यपि पूर्वान्तत्वपक्षे दोषद्वयं वर्तते किन्तु तत् दोषद्वये निवृत्तिः तत्तद्वचनेन परहर्तुं शक्यते इति हेतोः पूर्वान्तत्वपक्ष एव अत्र सिद्धान्तितः इत्येतावता अयं पाठः सम्पन्नः इति शम्।